प्रिय प्रेक्षकाः नमस्ते समृद्धि वार्ताः श्रूयन्तां प्रवाचकः डॉक्टर मारार्जी। पश्चिमेष्या युद्धसङ्घर्षः तात्कालिककाले शान्ते सति कण्णूर् विमानपत्तनस्थानात् स्थगितानां विदेशयात्राविमानानां सेवनानि पुनरपि सक्रियरूपेण आरब्धुं विमानयात्रासङ्घाः निश्चिक्युः। प्रतिवारं 170 विमानयात्रासेवनानि एव पुनरारप्स्यन्ते। UAE, ഖത്തർ, സൗദി, കുവൈത്ത്, ബഹ്റിൻ, ഒമാൻ രാഷ്ട്रेभ्यः एव यात्रासेवनानि पुनः क्रमीकरिष्यन्तीति सङ्घाधिकृताः न्यवेदयन्। एर् इण्डिया, इण्डिगो विमानसङ्घाः एव यात्राविषये सज्जाः भवन्ति। भारतराष्ट्र स्थलसेना मेधावी स्थाने लेफ्टिनेंट जनरल धीरज सेत् महोदयं केन्द्रसर्वकारः नियुक्तवान् अस्ति। जून मासस्य 30 दिने सः अधिकारपदम् आरुह्यति। वर्तमानकाल मेधावी श्री उपेन्द्र द्विवेदी महोदयः विरमिते स्थाने एव अस्य प्रवेशनम्। यत्कालं स्थलसेनायाः उपमेधावी स्थाने सः प्रवर्तते स्म। राष्ट्रपति अस्य निर्णयस्य अङ्गीकारम् अदात्। 1920 वर्षात् प्रभृति स्थलसेनायां विविधस्थानानि सः अलङ्कृतवान् आसीत्। धन्यवादः।